ॐ घण्टाकर्ण महावीर सर्वव्याधिविनाशक विस्फोटक भये प्राप्ते रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभि रोगासत्र प्रणश्यन्ति कफोद्भवा तत्र राजभयं नास्ति यान्ति कर्णे च पाक्षयं साकिनीभूतवेताला राक्षसा प्रभा ॐ घण्टाकर्णमहावीर सर्वव्याधिविनाशक विस्फोटक भये रक्ष रक्ष महाबल यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभि रोगासत्र प्रणश्यन्ति वातपित्तकफोद्भवा तत्र राजभयं नास्ति यान्तिकर्णे च पाक्षयं भूतवेताला राक्षसा प्रभवन्ति न न काले मरणं तस्य न च सर्पेण दृश्यते अग्निचोरभयं नास्ति नास्ति तस्याप्यरिभयम् ॐ ह्रीं श्रीघण्टाकर्णनमोस्तुते ठः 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 स्वाहा ॐ क्रों ब्लों ब्रीं महावीरघण्टाकर्णनमोस्तुते ठः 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 स्वाहा